प्रार्थनया वयम् आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमामाद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। सर्वेषाम् आगतानां स्वागतम्। नमस्ते महोदय। नमस्ते। सम्प्रति महाकवेः कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमसर्गस्य अध्ययनम् अस्माभिः क्रियमाणमस्ति। गतवर्गे 17 तथा 18 श्लोकयोः अध्ययनम् अस्माभिः कृतम्। रेखामात्रमिति क्षुण्णादामनो वर्त्मनः परम् न व्यतीयुः प्रजास्तस्य नियन्तुर्नेमि वृत्तयः। 17 श्लोकः। कवि वदति यथा रथस्य अग्रभागे विद्यमानेन चक्रद्वयेन कृतं चिह्नम् एव पृष्ठभागे विद्यमानं चक्रद्वयम् अनुसरति, तादृशमेव दिलीपस्य प्रजाः अपि पूर्वजैः अभ्यस्तात् आचारव्यवहारपद्धतेः ईषदपि विचलिताः न भवन् इति सः वदति। यथा दिलीपः करोति, आज्ञां ददाति, तादृशमेव प्रजाः अपि कुर्वन्ति। पुनश्च 18 श्लोकम्। प्रजानामेव भूत्यर्थं सताभ्यो बलिमग्रहीत् सहस्रगुणमुत्सृष्टुम् आदत्ते हि रसं रविः। राजा प्रजाभ्यः बलं बलिम् अग्रहीत्। बलिम् इत्युक्ते करं, टैक्स् इति अग्रहीत्। परन्तु किमर्थं टैक्स् अग्रहीत्? प्रजाभ्यः एव टैक्स् अग्रहीत्, करम् अग्रहीत् इति स वदति। स्वस्य कोऽपि उपभोगाय न, परन्तु केवलं प्रजानाय हिताय रक्षणाय च बलिम् अग्रहीत्। भूति अर्थं, भूति इत्युक्ते वृद्धिः, तदर्थं सः प्रजाभ्यः करम् अग्रहीत्। एका उपमा अपि कवि ददाति। यथा रविः, रविः इत्युक्ते सूर्यः पृथिव्याः जलं शोषयति, तथा पुनः सहस्रगुणं कृत्वा वर्षारूपेण पुत्रं वर्षति इति। तादृशमेव राजा दिलीपः अपि प्रजाभ्यः धनं स्वीकृतवान्, परन्तु अन्येभ्यः मार्गेभ्यः प्रजाभ्यः एव दत्तवान् इति स वदति। एतावत् पर्यन्तं कापि शङ्का न विद्यते। अद्यतनश्लोकः वयम् आरम्भं कुर्मः। 19 श्लोकः, 19। सर्वे द्रष्टुं शक्नुवन्ति? आं महोदय। अत्र कविः किं वदति? सेना परिच्छदस्तस्य द्वयमेवार्थसाधनम्
शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि च तथा तेना परिच्छदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि च तथा सेना परिच्छदः मात्रमेव तस्य कृते परिच्छदः इत्युक्ते यदा छत्रः चामरः आदि ध्वजः पताकः यदा राजा गच्छति तस्मिन् समये तस्य समीपे स्युः केवलम् उपकरणमात्रमेव तस्य कोऽपि आवश्यकता न वर्तते परन्तु यदा राजा चक्रवर्तिनः दिलीपः तथा राज्यः अपि बहु विशालम् आसीत् अतः तस्य सेना अपि चतुरङ्गी सेना आसीत् चतुरङ्गी इत्युक्ते किं तस्मिन् तस्यां सेनायां गजः भवेयुः अश्वाः भवेयुः पदातिः भवेयुः तथा रथाः भवेयुः रथानि रथाः वा भवेयुः चत्वारि अङ्गानि यस्यां भवेयुः ता सेना चतुरङ्गी सेना इति वक्तव्यम् तादृशी सेना दिलीपस्य आसीत् परन्तु तस्य एवं कोऽपि उपकरणं मात्रमेव तस्य उपयोगः यदा राजा राज्यमस्ति ते तत्कारणेन सेना भवेत् इत्यनेन एव सेना अस्ति अन्य कोऽपि तस्य कारणं नास्ति किमर्थम् इति इदानीं कवि वदति द्वयमेवार्थसाधनं तस्य यदा दिलीपस्य यदा किमपि प्रयोजनं भवति तस्य कथं तस्य साधनं कर्तुं शक्नोति तस्मिन् श्लोके सः कवि वर्णयति शास्त्रेषु अकुण्ठिता बुद्धिः दिलीपेन सर्वे शास्त्राः अधीताः वेदानां न्यायशास्त्र शस्त्रशास्त्र सर्वे शास्त्राणाम् अध्ययनं तेन कृतम् तेषु शास्त्रेषु तस्य अकुण्ठिता बुद्धिः अकुण्ठिता न्यूनी न भवति which was not blunt so it was tikshana buddhi very sharp buddhi शास्त्रेषु अकुण्ठिता बुद्धिः मौर्वी धनुषि चातता धनुषि मौर्वी धनुषि भवन्तः जानन्ति इति धनुषि इत्युक्ते चापः धनुष्य तस्मिन् मौर्वी इत्युक्ते प्रत्यञ्चा प्रत्यञ्चा ज्या इति वक्तुमः रज्जुः यदा धनुषि रज्जुः भवति केवलं प्रत्यञ्चा एव आतता इत्युक्ते आतनोति आरोपयति यथा शास्त्रे कार्यं न भवति तदा धनुषि उपरि प्रत्यञ्चा यदा आरोपयति तस्मात् एक धनुष्टङ्कार आविर्भूतः भवति तस्मात् एव शत्रवः भीताः सन्तः पलायन्ते इति कविः वदति सेना परिच्छदस्तस्य द्वयमेवार्थसाधनं शास्त्रेष्वकुण्ठिता बुद्धिः मौर्वी धनुषि चातता यदा शास्त्रे बहु तस्य विश्वासः आसीत् 100% विश्वासः आसीत् शास्त्र विना स न कोऽपि किमर्थं कर्तुम् इच्छति विचलित न भवति यत् किमपि शास्त्रे कथितं ते शास्त्राधारेण यद् किमपि कर्तव्यं सः करोति अतः कुत्रापि प्रयोजनं भवति तर्हि तस्य शास्त्रेषु अकुण्ठिता बुद्धिः एव प्रथमम् एव कार्यं करोति यदा शास्त्रेण न कार्यं सिद्ध्यति चेत् धनुष्यं स्वीकरोति केवलं स्वीकरोति तस्मात् तस्य उपरि प्रत्यञ्च आतनोति इत्युक्ते आरोपयति केवलं धनुष्टङ्कारं करोति चेदपि शत्रवः भीताः सन्तः पलायन्ते इति स वक्तुम् इच्छति कविः तस्य सेनाः केवलम् उपकरणम् इव दृश्यते just like a paraphernalia because he was a king he has to have a chhatra chamara gajah ashvah तादृशमेव तस्य सेनाः अपि आसीत् it was सेनायाः कार्यं किं यदा रक्षणः यदा कोऽपि आक्रमणं करोति चेत् तस्मात् राज्यस्य रक्षणम् अथवा अन्य कोऽपि राज्यस्य उपरि आक्रमणं तु कदापि दिलीपः न करोति सर्वे चक्रवर्ती सम्राटः आसीत् तस्मात् उपरि तस्य उपरि अपि न कोऽपि आक्रमणं करोति सर्वे भीताः भवन्ति
यत् यस्मात् यदा धनुषः स्वीकरोति चेत् अस्माकं अन्तः निश्चयेन भवति इत्यनेन केवलं ते सर्वे भीताः भवन्ति। अनन्तरं सेना न केवलं किमपि यत् भवेयुः सेना तदेव इति अर्थम्। अन्य कोऽपि तस्य कारणं नास्ति यत् इतस्ततः गत्वा आक्रमणं कुर्यात् वा इतस्ततः करं स्वीकुर्यात्, न आवश्यकता तस्य वर्तते। यदा दिलीपः अस्ति तत्र तदेव अलम्, इतोपि आवश्यकता किमपि न वर्तते। तस्य दिलीपस्य प्रभावः कीदृशः आसीत् तादृशम् एतस्मिन् श्लोके कविः वर्णयति। अस्य अर्थ इति शब्दस्य प्रयोजनम् इति अर्थं वयं स्वीकुर्मः, न तु धनं। तस्य प्रयोजनम् इदा कथं कार्यं निस्सरति, तस्य कार्यं कथं कर्तुं शक्नोति। सेना अस्ति चेत् कर्तव्यं, परन्तु केवलं तस्य बुद्धिः, शास्त्रषु बुद्धिः अस्ति, शास्त्र मार्गदर्शिता बुद्धिः अस्ति तस्य। ततः सम्यक् रीत्या ये शास्त्रेषु ज्ञानमस्ति तद् अनुसारेण एव सः कार्यं करोति। यदा कदा किमपि न सम्भवति चेत् तस्य धनुषि प्रत्यञ्च आरोपयति। एवं तस्मात् धनुष्टङ्कारे एव शत्रवः भीताः सन्तः पलायन्ते। अस्तु महोदय, एतत् श्लोकः उपमा श्लोकः नास्ति महोदय। केवलं उपमा एव अस्मिन् शास्त्रेषु। अत्र उपमा कथम् अस्ति? उपमा नास्ति अत्र। नास्ति। ओके। सेना परिच्छदस्तस्य द्वयमेव। अत्र वाक्यद्वयम् अस्ति। यदा वयम् अन्वयः कुर्मः, प्रथमं वाक्यमस्ति सेना परिच्छदः तस्य, प्रथमं वाक्यम्। अन्यत् अन्वयः भवति द्वयमेवार्थसाधनम्। इदानीं साधनं साधने के इति सः वदति। शास्त्रेष्वकुण्ठिता बुद्धिः मौर्वी आतता धनुषी आतता मौर्वी इति सः वदति। इदानीं वयं पदच्छेदः कुर्मः। सेना परिच्छदः तस्य द्वयमेव अर्थसाधनं शास्त्रेषु अकुण्ठिता बुद्धिः मौर्वी धनुषी च आतता। आतता अस्तु। कृष्णप्रिया भगिनी अन्म्यूट् कृत्वा कृपया पदच्छेद यत् मया कृतं सन्धयः वदतु कृपया। नमस्ते महोदय। नमस्ते, स्वागतम्। नमस्ते महोदय। सेना परिच्छदस्तस्य परिच्छदः अधिकं तस्य विसर्गस्य सकारं सकारं न सकारादेशः। सकारादेशः परिच्छदस्तस्य विसर्गस्य सकारादेशः द्वयमेवार्थसाधनं द्वयमेव प्लस् असाधनं तत्र सन्धि अस्ति महोदय। द्वयमेव अर्थ, द्वयमेव अधिकम् अर्थ। ओके, द्वयमेव अधिकम् अर्थ सवर्णदीर्घसन्धि। उत्तमम्। सवर्णदीर्घसन्धि साधनं शास्त्रेषव कुण्ठिता। शास्त्रेषु प्लस् अधिकम् अकुण्ठिता व आगच्छति। उकार अन्तस्थः वर्णः यवरल, अन्तस्थाः वर्णाः सन्ति खलु। यवरल तर्हि का सन्धि भवेत् तत्र? यान्तावान्त न न न न यवरल। यवरल
इकस्य हाँ। इकस्य यण स्यात् इकवर्णस्य यणादेशः। ओ यणादेशः, इकस्य यणादेशः। हाँ, अस्तु। इ उ ऋ ऋ एते वर्णानाम् आदेश भवति य व र ल। यरल। अस्तु महोदय। कुण्ठितः बुद्धिर्मौर्वी, बुद्धिः मौर्वी, बुद्धिः अधिकं मौर्वी, विसर्गस्य लोपः। हाँ हाँ हाँ, विसर्गस्य विसर्गस्य मौर्वी, विसर्गस्य हाँ, विसर्गस्य मौर्वी नास्ति, बुद्धिर्मौर्वी। बुद्धिर्मौर्वी, हाँ तर्हि विसर्गस्य रेफः, हाँ, रेफः विसर्गस्य रेफादेशः। रेफादेशः। मौर्वी पुनः धनु, पुनः पुनः मौर्वी, अनन्तरम् धनुषि, अपरं पदम् धनुषि, च च अधिकम् आतता, हम्म, सवर्णदीर्घसन्धि उत्तमम् चातता। उत्तमम्। महोदय, आतता इत्युक्ते किम्? आरोपिता, सम्यक् रीत्या आरोपिता, स्ट्रंग। ओ अस्तु अस्तु, धन्यवादः। When we are tying the string of the dhanusha, thus Maurvi is called the Rajju and Atata is Atanoti, to tie properly. Dhanushi महोदय Atata Maurvi. महोदय शास्त्रेषु अवकुण्ठित न मध्ये न, शास्त्रेषु अवकुंठिता नति, शास्त्रेषु अकुंठिता। उकार अधिकम अकार, ओके शास्त्रेषु अकुंठिता। सन्देह नाम किं नाम? यण संधि। एण् सन्धि, ओके। उकारस्य वकारादेश। हा, अस्तु महोदय। अवगच्छन्ति वा सर्वे? तेना आं महोदय। परिच्छदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि चातता। परिच्छदः अधिकं तस्य विसर्गस्य सकारादेशः, द्वयमेव अधिकम् अर्थ सवर्णदीर्घसन्धिः, शास्त्रेषु अधिकम् अकुण्ठिता, यत्र यान्तावान्ता न भवेत् यणसन्धि एव, टङ्कणदोषः अस्ति अत्र। बुद्धिः अधिकं मौर्वी विसर्गस्य रेफादेशः च अधिकम् आतता सवर्णदीर्घसन्धिः। अस्तु, यथा सामान्य अर्थ वयं पठामः। दक्षा भगिनी कृपया अर्थं पठतु। राज्ञः दिलीपस्य सैन्यं तु छत्रचामरादिवत् शोभार्थमेव, किन्तु नीतिशास्त्रानुसारिणी बुद्धिः सज्यं धनुषश्च इति द्वयमेव सम्पूर्ण प्रयोजन साधकम् अभूत्। सैन्या तस्य सेना आसीत्, सैन्यम् आसीत्, परन्तु तस्य अर्थः कः? किमपि तस्य सेना स्थापिता, राज्ये अस्ति चेत् सेना अपि भवितव्या, परन्तु तस्य कारणं किम्? तस्य कारणं कस्य अस्मिन् उपरि, कस्य उपरि, देशस्य उपरि आक्रमणं न करोति, न कोऽपि तस्य राज्यस्य उपरि अपि आक्रमणं न करोति। केवल दिलीपस्य प्रभाव एव दृष्ट्वा सर्वे भयभीताः सन्तः पलायन्ते। न कोऽपि एतादृशः विचारमपि करोति यत् अहम् आक्रमणं करोमि दिलीपस्य राज्यस्य उपरि। यथा अन्यन्तं राज्यस्य मध्ये अन्तरे किञ्चित् समस्या आगच्छति चेत् यदा शास्त्रेषु अकुण्ठिता बुद्धिः, तीक्ष्णा बुद्धिः तस्य आसीत्,
तान् बुद्धि अनुसारेण सः कार्यं करोति। यथा शास्त्रे किं लिखितम् अस्ति, शास्त्रे यथा किं लिखितं मया किं कर्तव्यं, तेन अनुसारेण सः कार्यं करोति। अस्तु, इदानीं भावार्थः कोऽपि पठति वा? अहं पठामि वा महोदय? आं पठतु। अहमपि कस्यचित् पठामि। हाँ, अनन्तरं पठतु। सत्या भगिनी, सत्यादेवी। कस्यचित् अपि राज्ञः महत्पूर्णसाधनेषु सैन्यं प्रधानम् आद्यं च साधनं भवति, किन्तु दिलीपराजस्य विषये तथा न। तस्य सेना राज्ञः चिह्नरूपम् उपकरणम् एव, अर्थात् सैन्यमपि छत्रचामरादितुल्यं शोभार्थम् अभूत्। एवं सति शास्त्रनिष्ठा बुद्धिः चापे आरोपिता ज्या च इत्येते द्वे एव दिलीपस्य सर्वार्थसाधिके आस्ताम्। शास्त्रभूतं बुद्धिबलं पराक्रमी भुजबलं च इति साधनद्वये सति साधन अनन्तरं नापेक्षितवान् दिलीपः इति तात्पर्यम्। अस्तु, अवगन्तुं शक्नोति वा? आं महोदय। अन्यान् बोधयितुं शक्नोति वा? अस्य भावार्थस्य अर्थः कः? Shall I tell in English, महोदय? नो, आङ्ग्लभाषायां न वक्तव्यं। प्रयत्नं करोतु। शास्त्र पूतम् अर्थ किं? शास्त्र निपुणम्? आम्। अस्तु, सत्या भगिनी आङ्ग्लभाषायामेव वदतु। दिलीपस्य his army was just it's a royal symbol only. He had only the two ways of achieving his purpose. One, his mind committed to the what is that art, committed to the Shastras. Committed to the shastra, and second one is that bowstring fixed on the bow, that is mounted. उत्तम। सन्ध्या भगिनी वदतु, किम् अवगतवती एतस्मात् अर्थात्? स्वल्प कठिनं भवति। आङ्ग्लभाषायां वदतु, चिन्ता मास्तु। अन्य सर्वभाषा में कठिनं। हिंदी भाषया वदतु। इदानीं न महोदय। अस्तु, चिन्ता मास्तु। उमा चन्द्रशेखरन् महोदय, भवती वक्तुं शक्नोति वा? महोदय, मम प्रथम वर्गः। अस्तु, शोभा भगिनी, शोभा लोकुर् भगिनी, कृपया बोधय। भवती किम् अवगतवती? अन्म्यूट् भवतु। हिंदी भाषायाम् आङ्ग्लभाषायां यस्यामपि वक्तुं शक्नोति। दिलीपस्य बलं तस्य बुद्धेः भुजे एव अस्ति। आपको यही वर्ड नहीं बोलना है, आप अपने वर्ड में भी बोल सकती हैं कि ये श्लोक का अर्थ जो मैंने समझाया वो आप समझ पाई या नहीं पाई। आप इंग्लिश में भी बता सकती हैं, हिंदी में भी बता सकती हैं। चलिए, मैं ये अर्थ वाला हटा देता हूँ, आप एक खाली श्लोक दे करके बताइए।
हाँ, दिलीप राजा की बाहु में जो बल था और उसके बुद्धि में जो बल था, वही उसकी शान थी। उसके लिए उसे किसी सैन्य की या दूसरे कोई साहस की जरूरत नहीं थी। सिर्फ उसकी बुद्धि ही उसके लिए काफी थी, और उसका धनुष्य देखकर ही शत्रु पीछे हट जाता था। इतनी उसके धनुष, दिलीप ने धनुष उठाया है, इतना ही काफी था उसके शत्रु के लिए। बहुत अच्छे, बहुत अच्छे, बहुत अच्छे। ऐसे स्वस्य यदा वाक्यानि स्वकीयानि वाक्यानि यदा प्रयोजनं कर्तुं शक्नुवन्ति चेत् अहं बहु वदामि। उत्तमं भवति। दीपक महोदय, भवान् किमपि वक्तुम् इच्छति वा? आम्। वदतु। दिलीप राजा यथा वीर्यवान् अस्ति तथा कुशाग्रबुद्धिः अपि अस्ति। तत्कारणेन बहवः राज्ञः तस्य मैत्री इच्छन्ति। बहवः राजानः तस्य तस्य मैत्री इच्छन्ति। यदा किमपि विघ्नः अस्ति उद्भवति तदा तस्य सलाहः पृच्छन्ति इव। तस्य न अवगतं। तस्य तस्य मार्गदर्शनं। मार्गदर्शनं के इच्छन्ति? अन्य राजाः, अन्य राजानः। उत्तमम्, उत्तमं, बहु उत्तमं प्रयत्नं। मम एतस्य प्रश्नस्य उद्देश्य किं, यत् अहं यदा मया उक्तं भवन्तः सर्वे अवगन्तुं शक्नुवन्ति न वा इति मया अपि द्रष्टव्यं भवति खलु। यदा अहं संस्कृतेन वदामि तथा किञ्चित् क्लेशः भवितुम् अर्हति। यदा अहं संस्कृतेन सम्यक् रीत्या न वक्तुं शक्नोमि अथवा भवन्तः सर्वे अवगन्तुं न शक्नुवन्ति, पुनः वदतु, मम कोऽपि परिश्रमः न भवेति। यदा अहम् आङ्ग्लभाषायाम् अपि वक्तुं शक्नोमि, हिन्दीभाषायाम् अपि वदामि, परन्तु अस्य मूल उद्देश्यः किम् अस्ति, यत् भवन्तः सर्वे अवगच्छेयुः इति। उत्तमम्, अग्रे सरामः। महोदय, संस्कृतभाषायां प्रयत्नं करोमि वा महोदय? करोतु। दोषः अस्ति चेत् कृपया। दोषः अस्ति चेत् वयं चिन्ता मास्तु, अग्रे वयं तस्य परिशीलनं कुर्मः। तस्य सेना, दिलीपस्य सेना केवलं राजप्रीतिकम् आसीत्। तस्य उद्देशस्य सिद्ध्यर्थं केवलं द्वे मार्गाः आस्ताम्। एकं दट् इस् शास्त्रेषु दट् इस् committed on the kingcraft, अव्याहता बुद्धिः। द्वितीयं धनुष्ये निर्हितं धनुर्तारं, रैट् महोदय? धनुषी आतता मौर्वी प्रत्यञ्चा। केवलं सः प्रत्यञ्चाम् आरोपयति। सम्यक् यदा वयं न यावत् पर्यन्तं तस्य आरोपणं सम्यक् न भवति, तस्य उपयोगः अपि सम्यक् न कर्तुं शक्नुमः। तर्हि आरोप्यं सम्यक् भवेत्। आतता, I mean, has to be properly tightened, otherwise it is of no use. It can be very loose or it can be very tight. अस्तु महोदय। अस्तु, बहु उत्तमः प्रयत्नः। अस्तु, वयम् अग्रे सरामः। वदतु महोदय, क्षम्यतां महोदय। सज्यम् एतत् शब्दः अस्ति, तत्र अर्थं मध्ये भावः इसका कुछ लट लकार ऐसा कुछ है महोदय? ये क्या है? नहीं, सज्यम नहीं, सज्यम ये आपका कृदंत शब्द है, यत प्रत्यय के साथ में। यत प्रत्यय कृदंत शब्द है सज्यम। कहाँ तो तत्र उपरि, ऐ थिङ्क्
सर्वदा शास्त्र पुत्री पदम पर भुजबलम च इति साधन वे ते साधन तदपेक्षिवान। थोड़ा ऊपर है हाँ, महोदय। हाँ, सज्यम धनुष्य, शायद धनुषः च। सामाना। सज्यम मतलब जिसके ऊपर में ये जो जो प्रत्यंचा चढ़ाई हुई है वो वाला धनुष, सज्यम धनुष, जो आप उपयोग करने के लायक हो वो धनुष। जो धनुष जिसको बोलते हैं ना हम लोग, सज्ज है, कोई भी है वो रेडी है, इन दैट सेंस सज्ज, वो उपयोग के लिए रेडी है। अस्तु, रेडी है। उसका कुछ लकार रूप, लट लकार है? नहीं, सज्यम ये उसका विशेषण है, धनुष का विशेषण। कीदृशः धनुषः? सज्यम धनुषः। ओ, सज्यम धनुषः। अस्तु महोदय, समझ में आया। थैंक यू महोदय, धन्यवाद। हम लोग परीक्षा में बोलते हैं ना, सज्जा, आप लोग सज्जा कृतम वा भवन्तः सर्वे सज्जीकृतम वा, आप लोग ने तैयारी की या नहीं की, तो हिसाब से। हाँ, कहा तो सुना है लेकिन उसका समझ में नहीं आया। अभी समझ में आया। धन्यवाद। इंग्लिश मीनिंग आशुतोष महोदय भवान पठतु कृपया। नमस्ते महोदय। नमस्ते, स्वागत। अनलिमिटेड नॉलेज ऑफ द शास्त्रास एंड अनडिमिनिशिंग वैलर वर द ओनली टू मीन्स ऑफ सक्सेस फॉर किंग दिलीप। अवगतवन्तुं शक्नुवन्ति खलु? इदानीं यावत् आवश्यकता न भवति तावत् आङ्ग्लभाषायां न वक्तव्यं, तावत् पर्यन्तम् अहमपि आङ्ग्ल अर्थः न दर्शयामि। सर्वे प्रयत्नं कुर्वन्तु यत् संस्कृतेन एव अवगन्तुं शक्नुवन्ति। यतोहि अधिकजनाः एव कोविदाः अभवन् खलु, तर्हि अस्माभिः संस्कृत संभाषण कर्तव्यं, संस्कृत श्रवणं तस्य संस्काराः अपि भवेयुः। अस्तु, तस्य वयम् आदौ एकमेकं कृत्वा पदस्य अर्थं बोधयितुं प्रयत्नं कुर्मः। तस्य इत्युक्ते दिलीपराजस्य, तस्य सेना अनीकः, चतुरंगबलं सैन्यम् इति। अनीकः इति तस्य गीतायाम् अपि प्रयोगः वर्तते खलु। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा अनीकम् इत्युक्ते सेना। चमुः अपि वक्तुं शक्नोति। चतुरंगबलं यथा मया पूर्वमुक्तं, गजः, अश्वाः, पदातिः, रथाः सन्ति, तथा यदा चतुर अंगानि सन्ति चेत् चतुरंगबलम् इति वक्तुं शक्नोति। परिच्छदः, परिच्छदः केवलम् उपकरणमात्रमेव। आङ्ग्लभाषायाम् एक पदम् अस्ति पैराफेर्निया इति। Just like a sign of the sovereignty. Just as a king is going, so this thing has to be there. It is of no use, but just to show a sign of sovereignty. It is not there to protect him from rain. It is not there to protect him for anything. But just because he is the king, this thing has to go along with him. ध्वजाः, पताकाः एते सर्वे भवेयुः तेन सह। अस्तु, शास्त्रेषु आगमेषु नयशास्त्रे च, अत्र नयशास्त्र, न्यायशास्त्र, आगमाः, शास्त्रविद्या, शस्त्रविद्या, सर्वेषां विद्यायां ते पारंगतः आसीत्। अकुण्ठिता बुद्धिः, अव्याहता बुद्धिः, निर्बाधं व्यापृता बुद्धिः। अस्य अर्थः कः? अस्य तथा न्यूनी न भवति। यावत् पर्यन्तं वयं किमपि प्रत्येकस्मिन् दिने कुर्मः चेत् तस्य उपयोगः निरन्तरं भवति। यथा निरन्तरता भवति चेत् तस्य उपयोगः अपि तस्य कारणम् अपि श्रेष्ठं भवति, शिष्टं भवति, न्यूनी न भवति। So it is not diminished, it is not getting blunted, it is kept on kept sharp because of its continuous usage and reading of the different shastras and agamas on a daily basis. He was having 100%
what I say, Vishwasa in Shastra, and because of his Vishwasa in Shastras, he was totally dependent on them to carry on the day-to-day business of his Rajya. So when I try to convert both in Hindi, English, and Sanskrit, my language get confused. So I try to be in Sanskrit. I try to speak in Sanskrit. Okay. अकुण्ठिता बुद्धिः, अव्याहता बुद्धिः, अकुण्ठिता बुद्धिः तस्य कुण्ठनं न भवति. कुण्ठिता इति तस्य अकुण्ठति इति शब्दः अस्ति. लट् लकारे कुण्ठति इति शब्दः से अकुण्ठिता बुद्धि अत्र कृदन्तरूपेण आगच्छति. न कुण्ठति, न कुण्ठिता, अकुण्ठिता नैः समासः. धनुषी इत्युक्ते चापे. धनुष इति शकारान्त नपुंसकलिङ्ग शब्दः. धनुष शकारान्त, मूर्धन्य शकारान्त शब्दः. चाप इत्युक्ते अकारान्त शब्दः. धनुषी इत्युक्ते चापे. आतता मौर्वी च. मौर्वी इत्युक्ते स्ट्रिंग, रज्जुः. ज्या. आतता इत्युक्ते आरोपिता. सम्यक् आरोपिता ज्या धनुषी भवेत्. सर्वत्र सर्वदा भवति. So his dhanush was always ready to be put into use. Aropita jya, bowstring mounted on the bow always. So iti dvayameva tasya arthasya sadhanam. Yasya kumapi prayojanam bhavati. So he was either using his buddhi, intelligence, or if intelligence fails sometimes, then definitely he was trying to shastra. So he was taking the shastra in hand. Artha sadhanam, prayojanasya sadhanam. Arthasya avgamanam abhavat khalu? Mahodaya. तस्य दिलीपराजस्य सेना इत्युक्ते अनीकः चतुरंगबलं यथा मया उक्तं. गजाः, अश्वाः, पदातयः, रथाः एते चत्वारि अंगानि भवेयुः. परिच्छदः केवलम् उपकरणमात्रमेव. अस्य कोऽपि उपयोगः न भवति, परन्तु यदा राजः गच्छति चेत् तेन सह एते सर्वाणि भवेयुः. छत्र, चामरः, ध्वजा, पताकाः एते सर्वे स्वीकृत्य जनाः तेन सह गच्छन्ति. शोभा अस्ति. शोभा केवलं. केवलं शोभा अस्ति. केवलं शोभा मात्रमेव. शास्त्रेषु सर्वत्र साधनेषु यदा वेदे अपि भवति शस्त्रविद्या, शास्त्रविद्या, न्यायविद्या, न्यायशास्त्रं सर्वेषु शास्त्रेषु तस्य अध्ययनं भवति. प्रतिदिनं स अध्ययनमपि करोति. तेन कारणेन तस्य बुद्धिः अकुण्ठिता न भवति, सर्वदा शार्प् भवति. यथा यदा वयं प्रतिदिनं संस्कृतस्य अभ्यासं न कुर्मः तथा वयं विस्मरामः खलु. वयं इदानीम् अस्मिन् वाक्ये का विभक्ति भवेत्, अस्मिन् पदे विभक्ति का भवेयुः, अतः वयं न जानीमः, अस्माकं मनसि न आगच्छति. परन्तु यदा प्रतिदिनम् अस्माकम् अभ्यासः भवति चेत् निश्चयेन वयं कर्तुं शक्नुमः. अतः अहं वारं वारं वदामि, प्रतिदिनं न्यूनातिन्यूनं 10 वाक्यं सर्वे वदेयुः. यदा न वक्तुं शक्नोति लिखेयुः, लिखित्वा वदतु. इदानीं वयं वाक्यविश्लेषणं वयं कुर्मः. क्रियापदम् आसीत् अथवा बभूव इति अस्माभिः स्वीकृतम्. अत्र किमपि क्रियापदं न दीयते. सेना परिच्छदस्तस्य अत्र कोऽपि क्रियापदं नास्ति, परन्तु अध्याहृतम् अस्माभिः. आतता किं महोदय? आतता माउंटेड आरोपिता.
आरोपिता, सम्यक आरोपिता. Okay. That's not a Kriya Pada. No. Atata is all Krudanta Shabda. कीदृशी ज्या, कीदृशी ज्या, कीदृशी मौर्वी. दिस इज मौर्वी इति पदस्य पुनः विशेषणं. कीदृशी मौर्वी, आतता मौर्वी. कुत्र आतता, धनुषी आतता. क्रियापदम आसीत् अथवा बभूव. विभक्ति प्रथमा विभक्तौ सेना, परिच्छदः, अकुंठिता, बुद्धिः, आतता, द्वयम्, अर्थसाधनम्. अत्र मौर्वी मया न. सेना, परिच्छदः, अकुंठिता, बुद्धिः, आतता, द्वयम्, अर्थसाधनम्, मौर्वी इति प्रथमा विभक्तौ भवति. षष्ठी विभक्ते तस्य, तस्य दिलीपस्य. सप्तमी शास्त्रेषु, धनुषि, अव्ययम् एव च. इति द्वे अव्यये. यथा मया पूर्वम् उक्तम्, अस्मिन् श्लोके वाक्यद्वयम् अस्ति. प्रथमवाक्यस्य अन्वयम् एवं भवति. वयम् एकं चित्रमाध्यमेन वयं पश्यामः. बभूव. किं बभूव अथवा कः बभूव? सेना परिच्छदः बभूव अथवा परिच्छदः इति सेनायाः विशेषणत्वेन वयं प्रयोगं कर्तुं शक्नुमः. का बभूव? सेना बभूव. कीदृशी सेना बभूव? परिच्छद इव सेना बभूव. कस्य सेना? तस्य सेना. सो सेना तस्य परिच्छदः बभूव. प्रथमश्लोकस्य प्रथमवाक्यस्य अन्वयः. इदानीं द्वितीयवाक्यस्य अन्वयः वयं कुर्मः. शास्त्रेषु अकुंठिता बुद्धिः, धनुषि आतता मौर्वी च, तस्य द्वयमेव अर्थसाधनं बभूव अथवा आसीत्. बभूव अत्र पश्यन्तु. कर्ता का, कर्ता के अस्ति? द्वयम् एव अर्थसाधनम् अस्ति. अर्थसाधनं बभूव. किं बभूव? अर्थसाधनं बभूव. पुनः विशेषण रूपेण अर्थसाधनम् इति पदस्य विशेषणमति द्वयम्. द्वयम् अर्थसाधनं बभूव. संबंधः इति एव इति संबंध रूपेण अस्माभिः स्वीकृतम्. इदानीं किं द्वे अर्थसाधने भवति? अत्र बुद्धिः मौर्वी. बुद्धिः तस्य विशेषणमस्ति अकुंठिता. अकुंठिता बुद्धिः बभूव. कत्र अकुंठिता? शास्त्रेषु अकुंठिता बुद्धिः अर्थसाधनं बभूव. प्रथमं शास्त्रेषु अकुंठिता बुद्धिः अर्थसाधनं बभूव. पुनश्च अत्र मौर्वी साधन अर्थसाधनं बभूव. कीदृशी मौर्वी बभूव? आतता मौर्वी बभूव. कुत्र आतता? धनुषि आतता मौर्वी बभूव. अर्थसाधनं बभूव. अत्र च इति जॉइनिंग पदम्. बुद्धिः च मौर्वी च इति. बुद्धिः तथा मौर्वी अर्थसाधने बभूव इति अर्थः. संपूर्ण अन्वयं यदा वयं पश्यामः, तस्य सेना परिच्छदः एव आसीत् अथवा बभूव. शास्त्रेषु अकुंठिता बुद्धिः च, धनुषि आतता मौर्वी च इति एतद्द्वयमेव अर्थसाधनम् आसीत्. So what he used to do, he was not using his army for everything. Now here we don't have to take the meaning word by word. So the army may be in millions. He will not be able to do the job of a million person. But what he wants to say is, he was so impressive, or that his prashansa, he was everywhere was so much respected. No one even dared to invade his empire, or he never felt any need to
invade any other's empire also, because he was Chakravartina. अस्माभिः पूर्वं दृष्टं खलु आ आ आनाकवर्त्मनः तेषां रथम् आसीत् इति अस्माभिः पूर्वं दृष्टम्। आसमुद्रक्षीतीशानां समुद्रपर्यन्तं तेषां राज्यः आसीत्। अस्तु, एतावत् पर्यन्तम् अवगतं वा? आं महोदय। अस्तु, तर्हि तस्य सेना परिच्छदः एव आसीत्। तस्य अर्थसाधनं कारणं किं? what are the two usage of he was taking? शास्त्रेषु अकुंठिता बुद्धिः, धनुषी आतता मौर्वी. These two were the only two ways of getting his work done. अवगच्छन्ति वा? अस्तु, इदानीं व्याकरणंशः समासः ये सन्ति चेत् पठामि। सेना आकारान्त स्त्रीलिंग शब्द प्रथमा विभक्ति एकवचनम्। परिच्छदः परिच्छाद्यते अनेन इति परिच्छदः, which can be covered by someone, something, so it can be परिच्छाद्यते अनेन इति परिच्छदः। परि उपसर्गेण सह छद धातु णिच् प्रत्यय पुनः ख प्रत्यय। So this is, if you want to go deep into the Kridanta portion, then I have written this. परिच्छदः तस्य कथं तस्य उक्तिः उत्पन्नः कथम् अभूत्? परि उपसर्गेण सह छद धातु णिच् प्रत्यय घ प्रत्यय। परिच्छदः छादयति, टू कवरिंग, राइट। अर्थ साधनम, अर्थस्य साधनम, षष्ठी तत्पुरुष समासः। अर्थस्य साधनम, अकारांत नपुंसकलिंग द्वितीय एकवचनम्। अकुंठिता, कुंठिता कुंठ कुठी इति गति प्रतिघाते कुंठति इति लट् लकारे प्रथम पुरुष एकवचन। कुंठ इति धातोः अधिकं क्त प्रत्ययः। कुंठ धातोः अधिकं क्त प्रत्ययः स्त्रीलिंग शब्द। गति प्रतिघाते इत्युक्ते किं महोदय? गति प्रतिघात, so कुंठिता, when you are sorry, akuntita is blunt, so when it is not blunt, it is sharp, so you can have a pratighata with this, right? If someone is throwing something, is hammering you with something, you also can do the prahara with that. It is like that, sharp, anything which is sharp. अस्तु महोदय, प्रतिघातम व्याकुर्मः। आघात प्रतिघात। कुंठिता इत्यर्थे शार्प बुद्धि, तीक्ष्ण बुद्धि। कुंठिता बुद्धि, तीक्ष्ण बुद्धि, तीक्ष्णा बुद्धि। अकुंठिता न्यूना भवति, परन्तु अकुंठिता इत्युक्ते तीक्ष्णा। कुंठिता इत्युक्ते किञ्चित् कुंठी न्यूनी भवति तस्य। अच्छा, कुंठिता इत्यर्थे न्यूना बुद्धिः? न, अकुंठिता इत्युक्ते न्यूना। न, शास्त्रेषु अकुंठिता बुद्धि, अकुंठिता अत्र शार्प इंटेलेक्ट, शार्प इंटेलेक्ट। कुंठिता इत्युक्ते न्यूनी भवति। So when we say blunt, it is called kuntita. So when we say something is blunt, a weapon is blunt, so kuntitam astram. So it is blunt. But when the astram is not blunt, it is called, or it is sharp, akuntitam astram. आकारांत स्त्री प्रथमा एकवचन। अकुंठिता बुद्धिः। आतता आंग उपसर्गेण सह तनु, तनु विस्तारे तनोति तप प्रत्ययः। तनोति धातु, तन धातु, लट् लकारे प्रथम पुरुष एकवचन तनोति इति रूपं भवति। आ तनोति, आंग प्लस त, आ अधिकम तन धातु प्लस तप प्रत्ययः। आतता, आततः, आतता, आततम रूपत्रयं भवति।
अत्र यथा यतोहि मौर्वी इति पदस्य विशेषणमस्ति चेत् स्त्रीलिंग स्वरूपे तस्य उपयोगः। आकारान्त स्त्रीलिंग प्रथमा विभक्ति एकवचन। आतत इत्युक्ते विस्तारिता, स्ट्रेच्ड आउट, आरोपिता। बुद्धिः इकारान्त स्त्रीलिंग प्रथमा विभक्ति एकवचनम्। तस्य अर्थः कः? बुध्यते अनया इति बुद्धिः, जिसके द्वारा समझा जाता है वो बुद्धि। बुध्यते अनया इति बुद्धिः। बुद्ध धातु प्लस तिन प्रत्यय, बुद्ध धातु तिन प्रत्यय बुद्धिः। बुध्यते अनया इति बुद्धिः, बुद्धिः जिसके द्वारा समझा जाता है, सोचा जाता है वो बुद्धि। मतलब इसका अर्थ क्या? वही उसी जो जिसके द्वारा समझा जाता है वो बुद्धि। और बुद्धि शब्द का प्रादुर्भाव कैसे हुआ? बुद्ध धातु और तिन प्रत्यय बुद्धि, स्त्रीलिंग शब्द। शास्त्रेषु अकारांत नपुंसकलिंग शास्त्रम सप्तमी बहुवचन। शास्त्रेषु मौर्वी ईकारांत स्त्रीलिंग प्रथमा विभक्ति एकवचन। मौर्वी रज्जुः। धनुषी शकारांत धनुष शब्द नपुंसकलिंग सप्तमी एकवचन। धनुषी, धनुषी मौर्वी आतता। एतावत्पर्यन्तं कोऽपि सन्देहः अस्ति वा? महोदय एक सन्देहः अस्ति। तत्र अकुण्ठिता आकारांत स्त्रीलिंग कैसे हुआ महोदय? वो मुझे थोड़ा कुंठिता है ना, जैसे आकारांत है ना, कुंठिता है। हाँ, कुंठिता तो आकारांत हुआ ना लास्ट में। उसका क्या है? जैसे लता शब्द है तो लता में आकारांत है, अंत किसमें आकारांत है? अंत में आ आपको सुनाई देता है ना। हाँ, और बुद्धि स्त्रीलिंग है ना। बुद्धि स्त्रीलिंग है, उसमें आपको अंत में ई सुनाई देता है, बुद्धि ही, तो इकारांत शब्द हो गया। तो उसका विशेषण भी ये हो सकता है ना। हाँ, बुद्धि का अकुंठिता उसी का ही विशेषण है, तो वो स्त्रीलिंग है तो वो भी स्त्रीलिंग है, लेकिन अकुंठिती नहीं हो सकता। जो भी है वो अकुंठिता शब्द है। हम लोग वो हिसाब से स्त्रीलिंग में स्त्रीलिंग लेंगे। लिंग विभक्ति और वचन समान होने चाहिए। जैसे हम लोग बोलते हैं सुंदरी महिला, जैसे महिला शब्द है वो आकारांत स्त्रीलिंग है, लेकिन सुंदरी शब्द वो इकारांत है। हालांकि दोनों ही स्त्रीलिंग शब्द है। हम सुंदरा महिला नहीं बोल सकते क्योंकि वो पद नहीं है। जस्ट बिकॉज ये आकारांत है तुमको दूसरा भी आकारांत लगाना पड़ेगा, ये जरूरी नहीं है। आपको लिंग बरोबर होना चाहिए। स्त्रीलिंग है तो स्त्रीलिंग लगाना पड़ेगा। ठीक है। एकवारं पुनः श्लोकस्य उच्चारणं पारायणं कुर्मः। द्वित्रः जनाः अपि वदेयुः। सेना परिच्छदस्तस्य द्वयमेवार्थसाधनं शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि चातता। अहम् आह्वयामि, एकमेकं कृत्वा सर्वे वदतु। त्रिचत्वारः जनाः वदतु। शंकर महोदय, शंकर कट्टा महोदय, भवान् वक्तुम् इच्छति? नमस्ते महोदय। नमस्ते। सेना परिच्छदस्तस्य द्वयमेवार्थसाधनं शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि चातता। उत्तमम्, उत्तमम्। आशा भगिनी स्वागतं। भगिनी वक्तुम् इच्छति वा? आं भ्राता, प्रयत्नं करोमि। हाँ, करो। सेना परिच्छेदस्तस्य द्वयमेवार्थसाधनं शास्त्रेषु कुण्ठिता बुद्धिर्मौर्वी धनुषि चातता। आपको मालूम हो गया कि आपने गड़बड़ कहाँ पर की है। जी जी, आपको ब्रेक करके करके बोलना पड़ेगा। ये छंद के हिसाब से है। सेना परिच्छदस्तस्य, मेरे साथ बोलिए आप। सेना परिच्छदस्तस्य, परिच्छेद नहीं है, परिच्छद। सेना परिच्छदस्तस्य
सेनापरिच्छदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धिः शास्त्रेषु कुण्ठिता बुद्धि। नहीं, शास्त्रेषु कुंठिता बोलने से तो अर्थ अलग का अनर्थ हो गया। शास्त्रेषु अकुंठिता बुद्धि है, शास्त्रेष्वकुंठिता बुद्धि। शास्त्रेष्वकुण्ठिता बुद्धि। हाँ, शास्त्रेष्वकुंठिता बुद्धि ही बोलिए। शास्त्रेषु कुण्ठिता बुद्धिर। हाँ, अशु मत बोलिए। शास्त्रेष्वकुंठिता श्व शास्त्रेष्वकुण्ठिता बुद्धि। मौर्वी धनुषि चातता मौर्वी धनुषि चातता। और मीनाक्षी भगिनी वक्तुमिच्छति वा? धन्यवाद। सेनापरिच्छदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि चातता। उत्तम उत्तम, सम्यक्, धन्यवाद। अस्तु, तर्हि 20तमः श्लोकः वयं स्वीकुर्मः। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयः प्रारम्भा संस्कारः प्राक्तना इव। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयः प्रारम्भा संस्कारः प्राक्तना इव। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तनाः व। इदानीं पश्यतु, गूढाकार इत्युक्ते किं? गूढं, रहस्यमयं, समथिंग विच इज रहस्यमयी अस्ति। आकार इत्युक्ते मुखस्य भावः, मुखाकारः। यथा वयं आनन्दम् अनुभवामः चेत् अस्माकं मुखस्य भावः भिन्नः भवति। यदा क्रोधः अनुभवामः चेत् भिन्नः भवति, अस्माकं भ्रुकुटेः भावः अपि परिवर्तयते खलु। तादृशमेव मुखाकारे अपि भावः भवति। चेष्टा, इंगित इत्युक्ते चेष्टा, हस्तचेष्टा कर्तुं शक्नोति वा पादनुसारेण चेष्टां कर्तुं शक्नोति। चेष्टां यथा कुर्वन्ति चेदपि बहु गूढः भवति। यथा सः किं दिलीपस्य हावभाव कीदृशम् आसीत्, मुखस्य भावः कीदृशः आसीत्, यत् अत्र कोऽपि न ज्ञातुं शक्नुवन्ति। तस्मिन् सः किं विचारयति सः न कोऽपि वक्तुं शक्नोति। तस्य संवृतमन्त्रस्य इत्युक्ते मन्त्रः इत्युक्ते किमपि मन्त्रणा तेन कृता, मन्त्रिणः सह बहु गूढः भवति, गुप्तः भवति। संवृतः इत्युक्ते अपि गूढः भवति। मन्त्रः इत्युक्ते यत् किमपि मन्त्रिणा सह कृता, ते अपि बहु गूढः स्थापितम्। सर्वे जनाः अवगन्तुं न शक्नुवन्ति यत् सः किमपि कार्यं कर्तुं प्रभवन्ति स्म। सः कमपि जनान् न उद्घोषयति यत् अहम् एतत् कार्यं कर्तुम् इच्छामि। There are some works which has to have some privacy before doing it. रहस्यं महोदय, रहस्यमय भवेत्, गूढं रहस्यमय भवेत्। So he was doing some work before. So तस्य संवृतमन्त्रस्य चेष्टा गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः। फलानुमेयाः, फला अनुमेयाः, अनुमातुं योग्याः। यावत् पर्यन्तं फलस्य परिणामः न भवति तावत् पर्यन्तं जनाः अवगन्तुम् अपि न शक्नुवन्ति यत् राजा किं कृतं। राजा तस्य कार्यपद्धतिः कथम् आसीत्, के जनान् तेन स्थापितवान् आसीत् इति सः कोऽपि न वक्तुं शक्नोति। यावत् फलस्य प्राप्ति भवति, यावत् फलोदय भवति, तावदेव सः सर्वे जनाः ज्ञातुं शक्नुवन्ति यत्
अस्माकं राज्ञा ये कार्याणि कृतानि, यानि कार्याणि कृतानि। प्रारम्भः इति अत्र एका उपमा ददाति। कीदृशः प्रारम्भः इत्युक्ते कार्याणि इत्युक्ते राज्यकार्याणि, यत् राज्यस्य कार्याणि ये दिलीपेन कृतं ते बहु गूढं रहस्यकृत गोपितः अस्ति। न कोऽपि तस्य मुखाकारे वा तस्य कोऽपि चेष्टया वा न कोऽपि अवगन्तुं शक्नोति। फलानुमेय यावत् पर्यन्तं फलस्य प्राप्ति न भवति, प्रारम्भः इत्युक्ते तस्य कर्मणः कार्यं यावत् पर्यन्तं प्रारम्भाः फलानुमेयाः न भवन्ति तावत् पर्यन्तं कोऽपि अवगन्तुं न शक्नुवन्ति यत् एतत् कार्यं कथम् अभवत्। अस्तु, अत्र कविः एकाम् उपमां ददाति। संस्काराः प्राक्तना इव, प्राक्तना पूर्वजन्मनि, यथा पूर्वजन्मनः यत् कोऽपि संस्काराः भवन्ति खलु, एतस्मिन् जन्मने वयं तस्य लक्षणानि वयं द्रष्टुं शक्नुमः। यथा कोऽपि लघुवयसि बालकः अस्ति, बहु सम्यक् गातुं शक्नोति, सम्यक् श्लोकानाम् अध्ययनं कर्तुं शक्नोति, परन्तु तस्य वयसि बहु लघु अस्ति। परन्तु वयं तत्र वदामः खलु पूर्वजन्मनि संस्काराः भवेयुः। तादृशमेव यावत् पर्यन्तं परन्तु तस्य संस्काराः भवेयुः वयम् अनुमेयं कुर्मः खलु, अनुमानं कर्तुं शक्नुमः, ऊहां कर्तुं शक्नुमः। We can just guess that this can be the Purva Janma Sanskara. Because of that, he is so doing just so beautifully or brilliantly. We are just guessing this. Phalanumeyaha prarambha. Yavat phalasya udayana bhavati. Tavat paryantam kopi gnatum shaknomi. Sarve uhante sma. Uham kurvanti sma. Anumanam kurvanti sma. Yat asmakam ragna ena yani karyani kartani. तावत् पर्यन्तं यथा संस्काराः प्राक्तना इत्युक्ते पूर्वजन्मनि ये कार्य अस्माकं कोऽपि पापं कृतं वा पुण्यं कृतं वा तस्य अर्थः कथं भवति, अस्मिन् जन्मनि एव तस्य लाभः वयं प्राप्नुमः इति सर्वे वदन्ति। यदा कोऽपि बालकः, यथा मया उक्तं, कोऽपि बालकः लघुबालकः अस्ति परन्तु सम्यक् रूपेण श्लोकस्य अध्ययनं कर्तुं शक्नुवन्ति, तथा यथापि तेन श्लोकः न अधीतः, सम्यक् ज्ञानं न अधीतं, परन्तु श्लोकस्य पारायणं सम्यक् कर्तुं शक्नोति, गीतमपि सम्यक् रीत्या गातुं शक्नोति, तस्य वयं वक्तुं शक्नुमः पूर्वजन्मनः संस्काराः भवेयुः अस्मिन्, अन्यथा न सम्भवति एतादृशं तस्य प्रयत्नः। So what he is trying to say that tasya samvrta mantrasya mantrah tasya ye what he was doing, the discussion with the ministers, he was kept in such a rahasyamaya form, such a gupta form that no one can guess also by his gestures or mukha agni and gestures and the facial expressions. So whatever is going inside him or whatever is going inside his mind, no one could guess. Yavat paryantam phalasya udayana bhavati. He was doing some work like what we had done, parmanu asmakam parmanu bomb abhavat tasmin samaye kopi उहामपि कर्तुं न शक्नोति यत् अस्माकं परमाणु एक विस्फोटनं भवितुम् अर्हति तस्मिन् समये। अमेरिका देशः अपि न किमपि उहां कर्तुं शक्नोति स्म। तादृशं गुप्तः अस्माकं कार्यमासीत्। बहु न्यूनाः जनाः कार्यं जानाति स्म, एतादृशं कार्यमपि कुत्रापि प्रचलति, परन्तु यथा परमाणु बॉम्ब हम वदामि तत्र विस्फोटनम् अभवत्, सर्वं विश्वमपि विश्वव्याप्त न्यूस् खबरं सर्वे ज्ञातुं शक्नोति यत् एतादृशं भारतदेशेन कृतम्। So face is the index of the mind is wrong in this yes, shloka. He was able to keep his expression very subtle. He was able to hide his emotions.
and by his gestures, no one could get the knowledge that he's trying to do something, right? If I am doing some gestures to some other person or my staff or my, say for example, if I am a prime minister, if I have to do something with my defense minister, I have something by chesta, by hand gestures or something that he and me only knows. No other person knows in the world. So accordingly, whatever the charcha, what he was doing with the mantri naha, charcha was so kept in secrecy that no one could understand it. Yavat paryantam tasya phalasya praptihi na bhavati. Phalasya anumeyaha, yavat paryantam anumeyaha ityukte anumatum yogyaha, which can be whatever you say, guessed, which can be guessed. Not able to predict beforehand, not able to predict beforehand. So when the parinama is known to everyone, then only we can guess that he might have done this work this way, or he might have appointed this and this person or this many person to do the job, but not before that, or not while the work is being done. Okay, अवगतुं शक्नोति वा? या महोदय। अस्तु, अत्र संवृतमन्त्रः इत्युक्ते रहसि स्थापितः मन्त्रः, यदा रहस्ययुक्तं गुप्तः इति वयं वक्तुं शक्नुमः। शब्दद्वयम् अस्माभिः द्रष्टव्यमत्र। संवृतमन्त्रस्य, संवृतः इत्युक्ते गुप्तः, इंगितस्य चेष्टया माध्यमेन, आकार माध्यमेन, आकार इत्युक्ते मुखस्य आकार विकार यः भवति तस्य चेष्टया माध्यमेन न कोऽपि अवगन्तुं शक्नोति यत् सः मनसि किं चिन्तयति। राज्ञः बहूनि कार्याणि भवेयुः खलु, तस्य राज्य कथं भवति, तस्य सेनायाः कथं कार्यं कुर्वन्ति, राज्ये कोऽपि शत्रवः आक्रमणं न करोति चेत् तस्य सेनायाः कार्यं सम्यक् भवति। राज्ये कापि दुष्कालः न भवति, तस्य सर्व धान्यम् आदि फलानि सर्वे प्राप्तुं शक्नुवन्ति, तस्य कृषिकार्यं सम्यक् भवति, एतादृशं सर्वे ऊहां कर्तुं शक्नुवन्ति। अस्तु, इदानीम् एकमेकं कृत्वा पदस्य वयं कुर्मः। पदच्छेदः तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तनाः अपि भवेत्। अत्र प्राक्तनाः इव, श्लोके यथा विसर्गस्य लोपः भवति, परन्तु यथा पदच्छेदः कुर्मः तर्हि स्थापितव्यम्। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च तस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तनाः इव। रक्षा भगिनी सन्धयः वक्तुं शक्नोति वा? अन्वित् भवतु। तस्य संवृत मन्त्रस्य गूढाकारः, गूढाकारे समस्तपदमस्ति न? गूढाकारे इंगितस्य समस्तपदमस्ति, परन्तु अस्मिन् पदे सन्धि अस्ति। आम्, तत् वक्तव्यम्।
इन् सन्धि न किमर्थं यण् सन्धि? इकारस्य एकार भवति गुडाकारे। आदौ गूढाकार इति वदतु। एतस्मिन् पदे का सन्धि भवति? गूढाकारः। गुडाकारः। हाँ, एतस्मिन् पदे का सन्धि अस्ति? गुडाकार इङ्गितस्य। हाँ, इङ्गितस्य एतानि न स्पृशतु। गूढाकार एतस्मिन् पदे एव पश्यतु। गुडाकार દક્ષાબેન, અત્યારે ખાલી ગુઢાકાર એ જ શબ્દ જુઓ, એની અંદરમાં કઈ સંધિ છે જુઓ, બીજું હમણાં પદ છોડી દો, ખાલી ગુઢાકારમાં જુઓ. ગુઢાકાર એમાં તમને વિસર્ગ ક્યાં દેખાય છે? ના ગુઢાકાર ગુઢાકાર ગૂઢ અધિકમ આકાર ગુઢાકાર સવર્ણ દીર્ઘ સંધિ. गूढ अधिकम आकार गूढाकार. इदानीं गूढाकार अधिकम इंगित अकार इकारयोः योग भवति चेत् गुणसन्धि भवति. गूढाकारेङ्गित गुणाकार इंगित गूढाकार इंगित गूढाकारेङ्गितस्य च तस्य च फलानुमेय फलान अनुमेय. फलान शब्द नहीं, फलानुमेय यथा समस्तपदं भवति चेत् विभक्तेः लोपः भवति खलु. फलानुमेयः प्रथमा विभक्ति. तर्हि एतस्मिन् पदे का सन्धि भवेत्? फल अनुमेय. अनुमेय. हाँ, फल अनुमेयः का सन्धि अस्ति अत्र? सवर्ण दीर्घ संधि. अरे सत्यमेव, सवर्ण दीर्घ संधि. फल अनुमेयः फलानुमेयः सवर्ण दीर्घ संधि. प्रारंभाः. इदानीं फलानुमेयाः प्रारम्भाः. इदानीं फलानुमेयाः प्रारम्भाः, एतयोः मध्ये का सन्धि? फलान् अनुमेय. फलानुमेय पति. हवे फलानुमेयाः प्रारम्भाः एतयोः मध्ये उपसर्ग प्रारंभ रंभ रंभ. उपसर्ग પછી જાય છે. उपद्मानीय विसर्गस्य उपद्मानीयः. फलानुमेयः प्रारम्भाः फलानुमेयाः प्रारम्भाः फलानुमेयः प्रारम्भः विसर्गस्य उपद्मानीयः सन्धिः. उपद्मानीय. अत्र या सन्धिः दृश्यते फलानुमेयाः, अत्र विसर्गस्य उपद्मानीयः भवेत्. इदानीं प्रारम्भाः संस्काराः वदतु. प्रारम्भाः संस्काराः. आरंभ आरंभ. नहीं, प्रारम्भः एव अत्र आवश्यकता नहीं. प्रारम्भाः संस्काराः. पदमस्ति प्रारम्भः संस्काराः. प्राक् न इव. नहीं, प्रारम्भाः संस्काराः अनयोः पदयोः मध्ये का सन्ति? अन्य कोऽपि भागं वोढुम् इच्छति वा? सर्वे म्यूट् वा वीडियो द्वित्रे जनाः एव वदन्ति. अहम् इच्छामि यत् सर्वे जनाः भागं वहन्तु इति. भागं वहन्तु. प्रारम्भाः संस्काराः विसर्गस्य सकारादेश ऑप्शनल भवति. अत्र प्रारम्भः संस्काराः. इदानीं संस्काराः प्राक्तना.
संस्काराः विसर्गस्य अगेन उपद्मानीय महोदय। उत्तमं। विसर्गस्य उपद्मानीयः। प्राक्तनाः अधिकम् इव। विसर्गस्य लोपः। उत्तमं। कथं लोपः जातः? किमर्थम्? आकारः भवति किल? विसर्गस्य अनन्तरं स्वराक्षरः। स्वराक्षरात् पूर्वम् आकार अस्ति, अनन्तरं स्वराक्षर अस्ति अथवा मृदुव्यञ्जनं भवति चेत् विसर्गस्य लोपः भवति। This also has to be kept in mind. विसर्गस्य लोपः भवति, परन्तु किमर्थं लोपः भवति एतदस्मिन् अस्माभिः स्मर्तव्यं खलु। महोदय, फलानुमेयाः समस्तपदम् अस्ति किल, तत्रापि सन्धि कर्तुम् आवश्यकं वा? न, यदा समस्तपदं कुर्मः तर्हि तु सन्धि निश्चयेन भवेत्। समासे सन्धि निश्चयेन भवति। फल अनुमेयाः, फलानुमेयाः, फल अनुमेयाः, फलानुमेयाः। अकारान्त अकारान्त सवर्ण दीर्घ संधि। अकारान्त अकार अकार सवर्ण दीर्घ संधि। अस्तु। गूढ़ाकार गूढ़ अधिकम आकार सवर्ण दीर्घ संधि गूढ़ाकारः। गूढ़ाकार अधिकम इंगितस्य गुणादेशः। अकार इकारयोः मध्ये गुणादेशः भवति। फल अधिकम अनुमेयाः सवर्ण दीर्घ संधिः। प्रारंभाः अधिकम संस्काराः विसर्गस्य सकारादेशः। प्राक्तनाः अधिकम इव विसर्गस्य लोपः। इदानीं पश्यन्तु सामान्यार्थः यथा मया उक्तं। गुप्तमन्त्रणा आकारचेष्टितस्य, गुप्तमन्त्रणा आकारचेष्टितस्य राज्ञः दिलीपस्य कार्याणि तथैव फलानुमेयानि आसन् यथा पूर्वजन्म संस्काराः फलानुमेयाः भवन्ति। यथा फलानुमेयाः इति पदं विशेषणरूपेण भवति। प्रारंभः इत्यस्य पदमपि विशेषणं भवति, संस्कारः इत्यस्य अपि विशेषणं भवति। प्राक्तनः संस्कारः फलानुमेयः, पुरातनः अस्य प्रारंभः अपि फलानुमेयः। अस्तु। द्वयोः पदयोः विशेषणरूपेण फलानुमेयः भवितुं शक्नोति। अस्तु। गुप्त मंत्र आकार चेष्टितस्य, गुप्त मंत्र आकार चेष्टितस्य राज्ञः दिलीपस्य कार्याणि तथैव फलानुमेयानि आसन् यथा पूर्वजन्म संस्काराः फलानुमेयाः भवन्ति। यथा पूर्वजन्मनि अस्माभिः किं कृतं न कृतं वयं न जानीमः। एतस्मिन् जन्मनि यदा वयं तस्य किमपि फलं प्राप्नुमः तस्मिन् समये वयं ज्ञातुं शक्नुमः यत् एतत् किमपि पूर्वजन्मनि मया कृतं स्यात्। अस्तु। तादृशमेव वयम् ऊहां कुर्मः यत् अस्माभिः एतादृशं किमपि कृतं भवेत्। तादृशमेव अस्य राज्ञः प्रारम्भः, राज्ञः कार्याणि तादृशानि एव आसन् यत् कोऽपि न ऊहन्ति स्म। चेष्टितस्य इत्युक्ते बॉडी गेस्चर्स। चेष्टितस्य बॉडी गेस्चर्स। Akara is like facial expression, and ingitasya is like gestures. Gestures by hand or by feet or by anything. So there are two different words which needs to be focused upon in this is Samvruta Mantrasya and Budhakarengitasya. So once we go on learning these sort of words, we will get used to this thing. Samvruta Mantrasya, Budhakarengitasya. We have to bifurcate each and every word so that we can understand the meaning of it. Samvruta Mantra. This all, the entire word is a samasa, Bahuvrihi samasa. Samvrutaha Mantra Yasya Saha. And Budhakara Ingitasya Tasya Saha. It's like both are Bahuvrihi samasa.
विल कम टू दैट। महोदय हाँ वदतु। संवृतमन्त्रस्य इत्युक्ते संवृतः इत्युक्ते गुप्तः, संवृतः इत्युक्ते गुप्तः, मन्त्रः इत्युक्ते अत्र येन मन्त्रिणः सह किमपि मन्त्रणा क्रियमाणा भवेत् ते सर्वे गुप्त स्थापयति, न कोऽपि अवगन्तुं शक्नोति। बाह्य मुखाकारेण वा तस्य चेष्टया न कोऽपि ऊहां कर्तुं शक्नोति। Secret, like he was keeping it very confidential. Confidential. Yes. महोदय, अहमेकं श्लोकं वक्तुम् इच्छामि। अत्र चाणक्यनीतिमध्ये मनसा चिन्तितं कार्यं वचसा न प्रकाशयेत्, मन्त्रेण रक्षयेत् गूढं, कार्ये चापि नियोजयेत्। चाणक्यः एतत् श्लोकः वदति। तादृशमेव सः करोति। अस्तु, तादृशमेव करोति स्म। यथा अस्माभिः दृष्टं यत् सः शास्त्रेषु तस्य अकुण्ठिता बुद्धिः आसीत्। अतः यत् शास्त्रेण लिखितं, यत् केनापि गुरुवः तेन गुरुणा उक्तम् आसीत् तादृशमेव सः करोति स्म। यत् अस्माभिः अत्र उद्घोषितं वा न उद्घोषितं वा, यत् तस्य कार्यस्य उद्घोषणा पुनः कर्तव्यं वा पुनः न कर्तव्यं वा इति सः चिन्तयन् सः चर्चां करोति तेन मन्त्रिणः सह, मन्त्रिभिः सह, क्षम्यताम्। अस्तु, अत्र भावार्थः वयं पश्यामः। कटाक्षवीक्षणेन हस्तसंज्ञया वा वक्तुः हृदयगतं विकार उहितुं शक्यः। So we can guess what is going inside the mind of a particular person by reading his facial expression and gestures. कटाक्षवीक्षणेन हस्तसंज्ञया वा वक्तुः हृदयगतं विकारः उहितुं शक्यः। परन्तु दिलीपराजस्य मनोभावः मनोविकारस्य गूढः भवति स्म। So what is running inside, what is he thinking about himself, or what is thinking about his praja or his kingdom, no one could guess. He was keeping it very confidential. इह जन्मनि विहितानां कर्मफलानां कारणं प्रत्यक्षं न ज्ञायते। इह जन्मनि विहितानां कर्मफलानां कारणं प्रत्यक्षं न जायते। पूर्वजन्मसु प्राप्ताः संस्काराः इति अनुमानम् तत्र प्रमाणम्। So whatever, as I have given an example of a small boy speaking a shloka or anything in a very young age, but we cannot understand how he is able to do in such a small age. So we just guess that maybe it is because of his purva janma sanskara. It is just our guesstimate. It is not that we 100% confirmly know that it is because of that only. We just are guessing that it is because of that purva janma samskara eva. So तादृशम् एवम् एव राज्ञः दिलीपस्य मन्त्रणाः काः सामदाम दण्डभेदनादि उपायानां क्रियान्वयनं कीदृशम् इति गुह्यं भवति स्म। कुत्रापि दाम दण्डः विदधातव्यं वा, कुत्रापि किमपि दातव्यं वा, दण्डदातव्यं वा इति यत् सः मनसि एव स्थापयति, सर्वान् न उद्घोषयति यत् अहम् एतादृशं कर्तुं गच्छामि। He was not telling before he is doing his work. So when the work is done, the people will be able to guess that the king might have done this accordingly. So we are having this sort of thing. सामदाम भेद दंड आदीनाम उपायानाम क्रियान्वयनम कीदृशम् इति गुह्यं भवति स्म। फलोदयस्य अनन्तरम् एव तद् अनुमातुं शक्यमासीत्। यथा फलस्य उदयः भवति तावत् तादृश तस्मिन् समये एव तद् अनुमातुं, we are not sure even after this,
but we are just guessing. It may be because of this work done by the king. We are, even after the work is getting done, we don't know that the king might have done this way or this way. We are just guessing. He might have done this way, or he might have used this and these people. So he was keeping his gestures very confidential, and he was not expressing his will to do this work before he actually doing the work. Okay, भावार्थ सर्वे अवगन्तुं शक्नुवन्ति वा? अवगन्तुं easy, Mahodaya, but words used in this bhavartha are little bit difficult for me. It's very high level language. अहं सरलं संस्कृतेन लिखित्वा पुनः प्रेषयिष्यामि. But you understood the meaning, right? Yeah, understood. But the words सामान्यार्थ पश्यतु. सामान्यार्थः अवगन्तुं शक्यते महोदय, परन्तु भावार्थः मध्ये कटाक्षवीक्षणेन, यदा कटाक्षवीक्षणेन अस्माकं भावः मुखे ये भावः आगच्छन्ति, तस्मात् अथवा हस्तसंज्ञया, by the sign of the language or body language, वक्तुः हृदयगतं विकारः उहितुं शक्यः. हृदयगतं यत् मनसि हृदि स्थापितं विचारः अस्ति चेत् उहितुं शक्नुमः. शक्यः उहितुं means guessing, उहां कर्तुं शक्नुमः. परन्तु दिलीपराज्ञस्य मनोभावः मनोविकारस्य गूढः भवति. So the king Dilipasya manobhava, whatever is the thought process, was very confidential, was very private. Even when whatever he discussion was he discussing with his mantri, his minister, he was also not letting other people know what that the discussion had been, because whether we are to do any yuddha or to have to do some good work, we have to do some send some detectives or some jasus or whatever you say to other country to get the news out of them. All were kept very confidential. No people can understand just by seeing the face or the gestures of Radha, what is going inside his mind and what he is going to do. Right? Mahodaya, meaning understood, Mahodaya, whereas the words Vyakaranamsa Vishya Upyogam Atra Vaktuhu Mantranaha Kaha, these words are Vaktuhu Vakta iti Shabda, Vaktru Shabda, Rakaranta Shabda, Vaktru. Vaktru Shabda, Tasya Rakaranta Shabdasya Shashti Vibhakti. Vaktuhu Yada Matru Shabda Asti, Matuhu, Vaktu Shabda Trich Pratyaya. Dhatu Vad dhatu, vach dhatu, vach. Vachah iti sashti rupam Mahodaya, vachas sabdasya. Vach dhatu ityukte vachah iti sashti rupam Mahodaya. Vach dhatu nasti. Vach yada dhatu bhavati te tasya vibhakti na bhavet khalo. Tasya latlakar bhavati, litlakar bhavati, bhavishyakal bhavati, tat kriyapadam bhavati. यावत् पर्यन्तं तस्य प्रत्यययोजनं न भवति तावत् पर्यन्तं शब्दरूपं न भवति, कृदन्तं न भवति. यदा कृदन्तं भवति तथा एव तस्य विभक्तिः आगच्छति खलु. तथा वच धातु त्रिच प्रत्यय भवति, कृदन्त प्रत्यय त्रिच प्रत्यय भवति चेत् तस्य वक्तृ इति रूपं सिद्ध्यति. त्रिच प्रत्यय. प्रत्यय अपि we don't know. I don't know Mahodaya, other side don't know, but I don't know about the pratyaya. It's like it's like for karta. When you are doing a karta, it's at two pratyaya which can be denotes a karta. Last time also I had discussed. One is renul pratyaya, like gayaka, akka. When you have a akka formation in the end of a word, gayaka, nayaka, so we'll have a it's called renul pratyaya. Gai dhatu and anul pratyaya will give gayaka. Nai dhatu is Navul Pratyaya Nayaka. So, right, this is Nayaka and Gayaka. Navul Pratyaya is give the Karta. Similarly, you can use a Karta with Trich Pratyaya also. Atra Pita Asti, Mata Asti. Tatra Pitru Shabda, Matru Shabda, Atra Vaktru Shabda, Vakta Vaktarau Vaktaraha, Neta Netarau Netaraha, Netru Shabda. सर्वे त्रिच प्रत्ययः शब्द प्रत्यांत शब्दाः. महोदय नेक्स्ट टाइम प्रत्यय वर्गः आरम्भं करोतु महोदय.
अस्तु अस्तु पश्यतु अत्र वाक्यविश्लेषणं तथा विभक्तयः। क्रियापदं बभूवुः बभूवुः अध्याहृतं बभूवुः बहुवचने अस्ति। विभक्ति प्रथमा विभक्ति प्रारम्भाः प्राक्तनाः संस्काराः फलानुमेयाः। षष्ठी विभक्ति तस्य संवृतमन्त्रस्य ऊढाकारेङ्गितस्य अन्वयम् अव्ययं च इव। बभूवुः विभक्ति प्रथमा प्रारम्भाः प्राक्तनाः संस्काराः फलानुमेयाः। षष्ठी विभक्तेः तस्य संवृतमन्त्रस्य ऊढाकारेङ्गितस्य अव्ययं च इव। इदानीम् अन्वयार्थः वयं पश्यामः। संवृतमन्त्रस्य इत्युक्ते किं? गुप्तविचारस्य यस्य मन्त्रिभिः सह कृता मन्त्रणा सीक्रेट काउंसिल इतरैः न ज्ञायते। So whatever the discussion he had with his council of ministers were kept secret. So the local people are not supposed to know all these things. These are all kept very confidential. Now samvruta ityukte avrutah, covered, guptah, sama upasarga vru dhatu kta pratyayah. Samvrutah, covered, kept confidential, samvrutah. तानि मन्त्रः यदा वेदः अपि अस्ति तदपि मन्त्रः, परन्तु अत्र मन्त्र इत्युक्ते गुप्तमन्त्रणा। मन्त्र्यते गुप्तं परिभाष्यते इति। गुप्तं परिभाष्यते, something, some mantrana which is kept very gupta, which is as a paribhashya, which can be described as a mantraha. Matri iti dhatu asti. Matri gupta bhashane iti dhatu ghai pratyaya. So ghai also give a karta. Yatha ramu ramate iti dhatu nasaya ghai pratyaya vayam vadama kurma chet ramah iti anupan padam vyam papumah. Ramu ramate iti dhatuna sah ghai pratyaya bhavati rama iti vayam prapnuh. Rama will be pratipadikam. So we have converted a kriya dhatu called ramu ramate and added ghai pratyaya to make it a krudanta pratyaya. It's called ram, pratipadikam called rama. And when we are adding this vibhakti pratyaya, sum pratyaya, prathama purush ramaha. Ramau Ramaha su aujas pratyaya. Astu. Dhatu atta pashyatu samvrutah avrutah guptah. Mantrah mantrete guptam paribhashyate iti. Iti mantrasya eva paribhasha asti. Something kept very confidential or mantrana. Ye mantrana kriyamana asi. Tat mantrana mantraha iti namna uchyate. Now, gudhakaringitasya cha guhyam. Gudham ityukte guhyam, confidential. Dhatuhu ka kah dhatu, guh dhatu plus kta pratyayah. Guha plus kta. Gudham. Gudhaha, gudham, gudha. Traya bhavepi bhavet. Rupani bhavet. Artha guptaha iti. Akara. Akaraha mukhabhavaha. मुखराग भ्रकुटी परिवर्तनं भवति इत्यादयः व्यक्तेः हृदय भावं प्रकटयति प्रकाशयति। ये मम भगिन्यः अत्र ये नृत्यकला जानन्ति नृत्यशास्त्रं जानन्ति ते सम्यक् अवगन्तुं शक्नोति यत् मुखभावे कथं वा मनसि यत् विचाराः प्रचलन्ति ते अभिज्ञातुं ज्ञापयितुं शक्नोति। नृत्यकलायां मनसि ये विचाराः सन्ति यदा किमपि क्रोधः अस्ति अहं प्रफुल्लितः अस्मि आनन्दितः अस्मि वा खिन्नः अस्मि ते केवल चेष्टामात्रेण मुखाकारेण एव ज्ञापयितुं शक्नोति। अत्र ये नृत्यकला जानन्ति ते सर्वे ज्ञापयितुं शक्नोति। तादृशमेव अत्र किं लिखितमस्ति मुखभाव मुखराग भ्रुकुटि तद्विकारैः तद् ज्ञातुं शक्नुवन्ति प्रकाशयति इति। इंगितं चेष्टितम चेष्टा yet cheshta something done by hand or legs or something is done cheshtitam.
Now we are combining all these three forms. Gudha, akara, ingita. Gudhakara ingitah. यस्य आकारः इंगितं च अप्रकाशितं भवति सः तस्य यस्य आकारः इंगितं च अप्रकाशितं भवति आकारः इत्युक्ते फेशियल एक्सप्रेशन इंगितं चेष्टादयः अप्रकाशितं गुप्तः गोपनीयः भवति तर्हि गूढाकारिङ्गितः तस्य राज्ञः दिलीपस्य प्रारंभाः उपक्रमाः कार्ययोजनाः प्राक्तनाः मनुष्य पूर्वजन्मसु उपार्जिताः कर्माः यथा वयं कुर्मः चेत् पूर्वजन्मनि ये ये कर्माणि अस्माभिः कृतानि पापं भवेत् वा पुण्य भवेत् वा किमपि पूर्वजन्मनि कृतानि वा प्राक्तना मीन्स जनरली वी कैन से पूर्वे भवाः प्राक्तना can be taken as last birth also and sometime before also. Purve bhavaha. Phalanumeyaha asan. Parinam drashtva anumatum yogyaha asan. Anumatum yogyaha anumeyaha. Phalanumeyaha phalam drashtva anumatum yogyaha phalanumeyaha. फलानुमेयाः फलं दृष्ट्वा अथवा परिणामं दृष्ट्वा अनुमातुं योग्याः फलानुमेयाः अत्र चित्रमाध्यमेन वयम् अन्वयं कुर्मः बभूवुः कर्ता फलानुमेयाः इव उपमानं संस्काराः कीदृशाः संस्काराः प्रारम्भाः संस्काराः अथवा प्राक्तनाः संस्काराः प्राक्तना संस्कारा इव फलानुमेयाः बभूवुः कस्य संस्काराः अथवा कस्य प्रारम्भाः तस्य दिलीपस्य प्रारम्भाः संस्काराः इव फलानुमेयाः पुनः विशेषणं पुनः गुढ आकारिङ्गितस्य पुनः कीदृशाः प्रारम्भाः गुढाकारिङ्गितस्य पुनः कीदृशः संवृतमन्त्रस्य च गुढाकारिङ्गितस्य च तस्य प्रारम्भाः संस्काराः प्राक्तना इव बभूवुः अन्वयः संवृतमन्त्रस्य गूढाकारिङ्गितस्य च तस्य प्रारम्भाः प्राक्तनाः संस्काराः इव फलानुमेयाः आसन् There are only two difficult words in this shloka, Samvrita Mantrasya and Gudhakaringitasya cha. So that we have to go through it time and again. When you have time, please go through the video, so we'll be able to understand. That is why I'm speaking this time more in English and less in Sanskrit, so that everyone can understand clearly. तस्य संवृतमन्त्रस्य गूढाकारिङ्गितस्य च प्रारम्भाः प्रारम्भः इत्युक्ते राज्ञः कार्याणि प्राक्तनाः संस्काराः पूर्वजन्मनि संस्काराः एव फलानुमेयाः यावत् पर्यन्तं फलस्य प्राप्ति न भवति तावत् पर्यन्तं न अनुमातुं योग्याः. So can anyone just give me a gist of this shloka? What you have understood till now? Can anyone try? English भाषायां वा संस्कृत भाषायां वा हिंदी भाषायां? अहं वदामि आङ्ग्लभाषायां. भगिनी संस्कृत भाषायां वदतु. प्रयत्नं करोमि. जनकः कहाँ आया यहाँ?
जनक नहीं, राजा, राजा को क्या बोलेंगे? राजा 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 दिलीपः राजा दिलीपः संवृत मंत्रस्य, मतलब पूरे यही शब्द आ जा रहे हैं ना संस्कृत में, फिर दूसरे शब्द तो आ ही नहीं रहे। अच्छा, आप इंग्लिश में बोलिए, आपको जो ठीक लगे उसमें बोलिए। तो द किंग was because of his mental and physical strength and mental ability and his previous knowledge, he was very good and adept at keeping all his political plans in secret, and he would convey to his ministers in a secret manner. He would indicate to them, but the ordinary people could not understand those indications, and in a secret manner he could convey to the ministers what they have to do. Okay. And that is why only after the task was completed, the Aam Janta would come to know what was in his mind. Very good. And because of that result only, they would come to know that, okay, perhaps he had already planned it, that's why this happened. Exactly. That's Thank it. you so much. Welcome. अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? मैं बोलूं? हाँ, शोभा जी बताइए। हाँ, दिलीप राजा उसका हर काम इस पद्धति से करता था कि उसमें इतनी गोपनीयता रखता था कि उस काम में उसके साथ कौन से मंत्री जुड़े हैं, किस पद्धति से वो कार्य कर रहा है, ये सब काम खत्म हो जाने के बाद ही लोगों के सामने आता था। बहुत उत्तम, उत्तम। हाँ। अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? अहं करोमि वा महोदय? हिंदी में करूं? का करोति? कृष्ण मैं अर्थ समझाने की कोशिश करूंगी। हाँ, करिए। आपने अभी तक क्या समझा है वो आप बताइए बस। हाँ जी, जब दिलीप राजा ने जो उनका कार्य था, जो राज्य का कार्य या वो जो प्लान करते थे, उसके बारे में उनके मुख पे या उनका हाथों का या बॉडी लैंग्वेज से किसी को कुछ पता नहीं चलता था। इतना भाव उनका कोई मुख पे भी कोई एक्सप्रेशंस नहीं दिखते थे, लेकिन जब कार्य हो जाता था तभी शायद लोग समझते थे, शायद राजा ने ये जो कार्य है उन्होंने ऑलरेडी मंत्रों से या डिस्कशन करके उन्होंने प्लान किया था और ये काम हो गया है, हो चुका है, ऐसे उनको होने के बाद ही पता चलता था। तब तक किसी को वो नहीं मालूम होता था, क्योंकि वो भी इतना पता चलता था, वो भी वो लोग गेस करते थे कि ऐसा शायद राजा ने किया होगा। हाँ, किया होगा, ऐसे वो गेस करते थे। फलानुमेयाः शब्द है ना, अनुमेयाः, अनुमातुं योग्य, अनुमानं कुर्वन्ति इसमें। हाँ, अनुमानं कुर्वन्ति। महोदय, अहमपि प्रयत्नं करोमि वा? हाँ, निश्चयेन। I want to add something only कि वो शायद इसीलिए बताता नहीं था कि लोगों को उसके फेलियर का पता ही ना चले। अगर वो पहले ही अनाउंस कर दे मैं ये करूंगा वो करूंगा, फिर नहीं कर पाए तो फिर वो कहेंगे कि ये तो राजा इज नॉट अ ग्रेट पर्सन, अपना वचन नहीं रखता है। इस तरह से उसके वचन भी रखे जाते थे, क्योंकि वचन वो देता ही नहीं था, गुप्त रखता था। जब हो गया तो कह देता था हाँ मैंने कर दिया। स्पोकन लाइक ए ट्रू पॉलिटिशियन। जी जी। अस्तु, अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? अहं वदामि वा महोदय? हाँ, सत्यलक्ष्मी भगिनी वदतु। दिलीपमहाराजः
दिलीपमहाराजस्य गुप्त आलोचनाः तस्य कटाक्षवीक्षणेन न प्रकटितः भवति। अन्ये कोऽपि दिलीपमहाराजस्य चिन्तनं न अवगन्तुं शक्नुवन्ति। सः आचरण अनन्तरं कार्यस्य आचरणानन्तरं उत्पन्नः फलस्य अनुसरेण अनुसरेण जनाः इति दिलीपस्य चिन्तनम् इति शङ्कितं शक्नोति। केवलं डौट् कर्तुं शक्नोति, तावदेव। उत्तमं भगिनि, धन्यवादः। अहं करोमि वा महोदय? सत्यादेवी भगिनी करोतु। परन्तु कन्नडभाषायां कन्नडभाषायां अहं तु न ज्ञातुं शक्नोमि। तर्हि भवती किम् उक्तवती आसीत् अहमपि न तस्य संशोधनं कर्तुं न महोदय, शक्नोमि। संस्कृतभाषायां प्रयत्नं करोमि। हिन्दी भाषायां वदतु। भवती हिन्दी अपि जानाति? हिन्दी न जानामि महोदय। अस्तु, चलो तर्हि संस्कृतेन। दिलीपस्य राज्ञः योजनाः गुप्ताः आसन्। तदा तस्य मनसि यत् प्रचलति तदपि तस्य शरीरद्वारा न दर्शयित्वा गुप्तः आसीत्। केवलं तस्य कार्यस्य परिणामं पश्यन् तस्य योजनाः पूर्वजन्मस्य जन्मनः नकारान्तशब्दः पूर्वजन्मनः what is that repercussions means प्रतिकूलता शक्यन्ते। करेक्ट महोदय? किञ्चित् shall I say in English पुनः वदतु। आङ्ग्लभाषायां वदतु भगिनी। वदतु। Mahodaya, his plans were kept hidden, and what was going on in his mind was also hidden by not showing up in his bodily gestures. Only by looking at the result of his work, plans could be inferred, just like the repercussions of past life. उत्तमम्। तर्हि अद्य पाठितः श्लोकद्वयं सर्वे अवगन्तुं शक्नुवन्ति इति मन्ये। सन्देहः नास्ति अत्र? महोदय, एकं वदतु सत्या भगिनी उक्तवती, यथा भगिनी उक्तवती तदा ये प्रत्ययाः वयं कोविदपर्यन्तं पठितवन्तः, अन्ये प्रत्ययाः भवान् कृपया बोधयतु। स्वीकरोमि कक्षा, चिन्ता मास्तु। अस्तु, let this Raghuvansham get over. At least first sarga gets over, then we'll take something extra. Sambhashanam api maya kartavyam bhavati. Sarve mayam sandesham preshayati yat sambhashana vargah api bhavet bhavan chalayatu iti. निश्चयेन मया प्रयत्नः भवति यत् अहं चालयामि। सप्ताहे एकवारं अस्माकं सम्भाषणवर्गः अपि भवति। भगिनीद्वयम् अपि अन्य सम्भाषणकक्षा चालयन्ति। तर्हि यावत् यथा यथा सर्वेषां सरलो उपयोगः भवति तस्मिन् वर्गे एव आगच्छेयुः सर्वे।
महोदय महोदय कोविड परीक्षा किं भवति? कोविड कोविदः परीक्षा हाँ, संस्कृत भारतेः चतुर्थस्तरस्य परीक्षा। संस्कृत भारतेः चत्वारः सोपानानि सन्ति खलु। अत्र प्रवेश परिचय शिक्षा कोविदः सर्वे अत्र कोविदः अत्र सर्वे अधिकाधिकं कोविदाः सन्ति। कोविदपरीक्षा उत्तीर्णाः। भाषाः प्रवेशाय यदिति सोपानम् अस्ति न तातो कृतवती, तदनन्तरं न कृतवती। चिन्ता मास्तु महोदय। कौमुदी